सुधिया श्रोतारः भवताम् समेषाम् हार्दिकम् स्वागतम् अभिनन्दनम् च आकाशवाण्याः श्रव्य संस्कृत पत्रिकायाः संस्कृत साप्ताहिक्याः नूतनेऽस्मिन् अंके। अहमस्मि दिव्यानन्द झाः। प्रियाः श्रोतारः, वयम् सुष्ठु जानीमः यत् वित्तस्य विद्यायाः च कियन् महत्वम् अस्माकम् जीवने, परं तयोः सम्यक् उपार्जनम् कथम् भवेत् इत्येतत् स्पष्टीकरोति सुभाषित मुखेन सुमधुरेण स्वरेण अस्मदीया सहयोगिनी लता आर्यः। शृणुमस्तावत्। क्षणशः कणशश्चैव विद्यामर्थं च साधयेत्, क्षणे नष्टे कुतो विद्या, कणे नष्टे कुतो धनम्। सीखने के लिए हर क्षण का उपयोग करना चाहिए और इसे संरक्षित करने के लिए हर छोटे सिक्के का उपयोग करना चाहिए। क्षण को नष्ट करके शिक्षा प्राप्त नहीं की जा सकती और सिक्कों को नष्ट करके धन प्राप्त नहीं किया जा सकता। मित्राणी, संप्रति अग्रे सरामः प्रसंग प्रभागं प्रति। पवित्रेस्मिन् श्रावणे मासे लयताल पूर्वकं भगवतः शिवस्य स्तवनं करोति अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। नागेन्द्र हाराय त्रिलोचनाय अस्मांगरागाय महेश्वराय, नागेन्द्र हाराय त्रिलोचनाय अस्मांगरागाय महेश्वराय, नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय, नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, ओम नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, ओम नमः शिवाय। अहो मधुरम भावभरितम च स्तवनम्। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिकीः वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी सुषमा कुमारी। प्रधानमन्त्रिणः नरेन्द्र मोदिनः मालदीव राष्ट्रपतेः इब्राहिम मोहम्मदस्य मध्ये जाते सम्भाषणे बहूनि सन्धिपत्राणि हस्ताक्षरितानि। प्रधानमन्त्रिणा गुजरातराज्ये धर्मपुरे 300 कोट्यधिक रूप्यकात्मिकाः श्रीमद् राजचन्द्र मिशन नामधेयाः विभिन्नाः परियोजनाः उद्घाटिताः। विदेशमन्त्री सुब्रह्मण्यम् जयशंकरः कम्बोडियायाः नोम पेन्ह प्रान्ते आसियान भारत विदेशमन्त्रिणाम् उपवेशने भागं गृहीतवान्। उपवेशनेऽस्मिन् स्वास्थ्य, कृषि, शिक्षा सम्बद्ध विषयाः चर्चिताः। केन्द्रीय विश्वविद्यालय प्रवेश परीक्षा 17 प्रदेशेषु बहुषु केन्द्रेषु च प्राविधिक प्राशासनिक कारणैः स्थगिता। पिंगली वेंकैया वर्यस्य 46वीं जयन्ती नवदिल्ल्यां तिरंगोत्सव रूपेण आमानिता। पात्रा चौल धनशोधन प्रकरणे शिवसेना दलस्य सांसदः संजय राउतः प्रवर्तन निदेशालयस्य निग्रहणे वर्तते। महिला क्रिकेट द्वन्द्वे भारत देशेन पाकिस्तान देशः 8 क्रीडकैः पराजितः। मान्याः श्रोतारः, अद्य ज्ञान विज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते दिल्लीस्थस्य इन्दिरा गांधी राष्ट्रिय कला केन्द्रस्य पाण्डुलिपि विभागे मुख्य सम्पादकाः डॉ कीर्तिकान्त शर्मा महाभागाः। सम्प्रति अस्मदीय सहयोगिना सुनील जोशिना साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति डॉ शर्मवराणां विचारान्।
बाल्यकाले गुरुमुखेन शुक्लयजुर्वेदस्य सांगोपांगम् अध्येतारः किञ्च अनेकेभ्यः वर्षेभ्यः अध्यापनमाध्यमेन इमां वैदिकीं शिक्षां सहस्राधिक छात्रेभ्यः निःशुल्कं वितरितवन्तश्च सन्ति कीर्तियुताः विद्वांसः डॉक्टर कीर्तिकांत शर्मवर्याः, ये हि आकाशवाण्याम् अस्माकं सह विशेष संवादाय अद्य सन्ति उपस्थिताः। आचार्याः, स्वागतं भवद्भ्यः संस्कृत साप्ताहिकी इति कार्यक्रमे। आचार्याः सुनील जोशी महोदयाः, अस्मिन् संस्कृत साप्ताहिक कार्यक्रमे श्रीमद्भिः भवद्भिः अहम् समाहूतः इति महत प्रमोदस्य विषयः। अतः अहम् अत्र भवताम् समुपस्थितानाम् च साभारम् अभिनन्दनम् कार्तज्ञम् च व्याहरामि। आचार्याः, भवन्तः सन्ति ब्राह्मी, खरोष्टी, शारदादि अनेकासाम् लिपीनाम् ज्ञातारः। अतः अहम् सर्वप्रथमम् ज्ञातुमिच्छामि यत् संस्कृतस्य विद्यार्थिनां कृते देवनागरी इति लिप्याः अतिरिक्तम् भारतीय लिपीनाम् ज्ञानम् किमर्थम् भवति आवश्यकम्? भारतस्य प्रतिष्ठे द्वे संस्कृतम् संस्कृतिस्तथा इति भवन्तः सर्वे अपि जानन्ति यद् अस्माकम् भारतीयानाम् वैदिकसंस्कृतिः अस्मिन् संसारे सर्वत्र सम्प्रतिष्ठिता, समाख्याता, महत्वपूर्णा च। वेदोऽखिलो धर्ममूलम्, अस्माकम् संस्कृतेः धर्मस्य च मूलम् अखिलो वेदः। वेदानाम् सम्यक् ज्ञानार्थम् वेदाङ्गादिग्रन्थाः अध्येयाः खलु। एते वेदवेदाङ्गशास्त्रादिग्रन्थाः अस्मत्पूर्वजैः हस्तेन लिखिताः, यथा वेद संहिता, ब्राह्मण आरण्यक, उपनिषदः। वेदाङ्ग इति शिक्षा, व्याकरण, छन्द, ज्योतिष, निरुक्त, कल्प इत्यादि। आगम, यंत्र, मंत्र, तंत्र, दर्शन, पुराण, इतिहास, विज्ञान, ज्योतिष, गणित, वास्तु, शिल्प, भूगोल, कला, संगीत, नाट्य, काव्य, व्याकरण, कोश, आयुर्वेद, धनुर्वेद, अर्थशास्त्र, कृषिशास्त्र, विमानशास्त्र, मानवशास्त्र, जैन एवं बौद्ध साहित्य इत्यादयो विषयाः तद् हस्तलिखितग्रन्थेषु विद्यन्ते। एते हस्तलिखितग्रन्थाः पाण्डुलिपिनाम्ना प्रसिद्धाः सन्ति। अतः पाण्डुलिपिग्रन्थेषु अस्माकं वेदस्य, भारतीयसंस्कृतेश्च सर्वमपि ज्ञानं, विज्ञानं च सन्निहितं वर्तते। अत एव पाण्डुलिपिग्रन्थाः अस्मभ्यम् अत्यन्तं महत्वपूर्णाः विद्यन्ते। एते पाण्डुलिपिग्रन्थाः देवनागरीलिपिम् अतिरिच्य शारदा ग्रन्थ, नेवारी, नन्दिनागर्यादि पुरातनीय विभिन्नलिपिषु अपि लिखिताः वर्तन्ते। वस्तुतः एताः सर्वाः अपि लिपयः ब्राह्मीलिपेः समुद्भूताः सन्ति। परं ब्राह्मीलिपि लिखिताः पाण्डुलिपयः न सन्ति। तदपि ऐतिहासिकदृष्ट्या ब्राह्मीलिप्यां प्रस्तरेषु, ताम्रादिपत्रेषु लिखिताः अभिलेखाः अतीव महत्वपूर्णाः भवन्ति। अस्मात् कारणात् वेदवेदाङ्गशास्त्रादिग्रन्थानां सम्यग्ज्ञानार्थं विद्यार्थिभिः पाण्डुलिपीनाम् अध्ययनम् अवश्यं कर्तव्यम् तथा अध्येयाः शिक्षणीयाश्च। एताः ब्राह्मी, शारदा, नेवारी, नन्दिनागर्यादयः सर्वा लिपयः। आचार्याः, भवन्तः सुदीर्घकालात् अनेकासाम् पाण्डुलिपीनाम् सम्पादनकार्यम् मुख्यसम्पादकरूपेण इन्दिरा गान्धी राष्ट्रिय कला केन्द्रे कुर्वन्तः सन्ति। अतः भवन्तः अस्माकम् श्रोतृजनान् बोधयन्तु यत् वस्तुतः आसाम् पाण्डुलिपीनाम् किमस्ति महत्त्वम्, किञ्च एतासु लिपिषु कीदृशम् अस्ति विशिष्टम् विज्ञानम् उपलब्धम्। यथा अहम् पूर्वमपि उक्तवान् यद् अस्माकम् पाण्डुलिपि ग्रन्थाः भारतीय संस्कृतेः ज्ञान विज्ञानस्य च निधिः वर्तते। यथा वेद संहिता,
ब्राह्मण आरण्यक उपनिषदादयः वेदांगम शिक्षा व्याकरण छंद ज्योतिष निरुक्त कल्पाश्च आगम यंत्र मंत्र तंत्र दर्शन पुराण इतिहास विज्ञान ज्योतिष गणित वास्तु शिल्प भूगोल कला संगीत नाट्य काव्य व्याकरण कोश आयुर्वेद धनुर्वेद अर्थशास्त्र कृषिशास्त्र विमानशास्त्र मानवशास्त्र जैन एवं बौद्ध साहित्य इत्यादयो विषयाः तद हस्तलिखित ग्रंथेषु विद्यन्ते। भवन्तो जानन्ति यत् सर्वमपि विज्ञानं वेदादेव समुद्भूतं तथा ज्योतिर्विज्ञानं यत्र आकाशीय ग्रह नक्षत्राणां ज्ञानं वर्तते वास्तु विज्ञानं यत्र वस्तोः विहस्य विज्ञानं अर्थात् गृहे दिशा विदिशां आधृत्य कथं निर्माणं कर्तव्यम् इति ज्ञानं वास्तुशास्त्रे विहितम् आयुर्विज्ञानं आयुर्वेदः चिकित्सा विज्ञान विषयेपि सर्वेपि जानन्ति अतः तद्विषये किमपि न वक्तव्यम् धनुर्वेदे अस्त्रशस्त्राणां विषयेपि भवन्तः जानन्ति खलु अतेव तदपि ज्ञातव्यम् विमानशास्त्रम् अर्थात् विमान निर्माण विषयकं विज्ञानं विमानशास्त्रे वर्णितमस्ति भारद्वाजस्य वैमानिकशास्त्रं प्रसिद्धं वर्तते तथा प्रकाशितमपि च वर्तते एवमेव कृषिविज्ञानम् अत्रापि कृषिपराशरः नामको ग्रन्थः पाण्डुलिपिषु वर्तते तत् कृषिविषयकं विशिष्टं ज्ञानं विद्यते एवमेव शिल्पादिशास्त्राणां विषयेऽपि अवगन्तव्यम् एवं प्रकारेण पाण्डुलिपिग्रन्थाः ज्ञानविज्ञानस्य च आगाराः भवन्ति अत एव पाण्डुलिपीनां विशिष्टं महत्त्वम् उपयोगिता च वर्तते। आचार्यः भवद्भिः आकाशवाणी श्रोतृजनेभ्यः प्राचीन भारतीय वाङ्मयस्य अनुसन्धान हेतोः अध्ययन हेतोः परिशीलन हेतोश्च लिपीनां पाण्डुलिपीनां च यन्महत्त्वं प्रतिपादितं तेन निश्चयेन सर्वेभ्यः कृते एका नवीना दृष्टिः प्राप्यते। अतः कार्यक्रमस्य अस्य श्रोतृजनपक्षतः अहं भवताम् अस्य विशेष संवादस्य कृते वितनोमि विशेषं धन्यवादम्। नमो नमस्ते। संस्कृत साप्ताहिकी कार्यक्रमे पाण्डुलिपि विषयकं समुचितं प्रश्नं पृष्ट्वा महत्सम्मानं प्रदत्तम्। अतो भवन्तः सर्वेपि धन्यवादार्हाः भवन्तु इति। डॉक्टर कीर्तिकांत शर्मा महाभागानां प्रेरकानि वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृत प्रेमिणः आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। वैश्विक संस्कृत मंच सम्बद्धस्य प्रकल्पस्य विदुषी समूह द्वारा संस्कृत दिवसम् अथ रक्षाबंधन पर्व उपलक्ष्य विशिष्टं व्याख्यानम् ऐषमः दशम्यां तिथौ सायं सार्ध षड् वादने आयोजयिष्यते। अन्तर्जाल माध्यमेन आयोजयिष्यमाणस्य व्याख्यानस्य विषयः अस्ति संस्कृत साहित्ये श्रावण पूर्णिमायाः महत्त्वम् इति। छत्तीसगढ़ संस्कृत सेवा संस्थानेन पञ्चदश दिवसात्मकः संस्कृत महोत्सवः अगस्त त्रिदिनांकतः आयोज्यते। अन्तर्जाल माध्यमेन सायंकाले चतुर्वादने आयोज्यमानस्य एतत् महोत्सवस्य विषयः नूतन शिक्षानीतौ संस्कृतस्य महत्त्वम् इति अस्ति। वडोदरा समीपस्थिते नीलकण्ठधाम पोचाई स्थले आजादी का अमृत महोत्सव इत्येतस्य अन्तर्गतं स्वामीनारायण गुरुकुल राजकोटस्य तत्वावधाने राष्ट्रिय संस्कृत शास्त्रार्थस्य आयोजनं विहितं यत्र अनेकेषां संस्कृत विश्वविद्यालयानां कुलपतयः सहायकाचार्याश्च सहभागितां कृतवन्तः। समेपि विद्वांसः गुजरातस्य राज्यपालेन सम्मानिताः। गुजरातस्य राज्यपालेन आचार्य देवव्रत वर्येण संस्कृताचार्याय प्रोफेसर रामनारायण द्विवेदी वर्याय संस्कृत संस्कृति रक्षक सम्मानं प्रदत्तम्। प्रोफेसर द्विवेदी वर्यः काशी हिन्दू विश्वविद्यालये व्याकरण विभागस्य अध्यक्षः अस्ति। उत्तराखण्डस्य डॉ शिवानन्द नौटियाल राजकीय स्नातकोत्तर महाविद्यालयस्य अथ मुंगेर विश्वविद्यालयस्य RDNDJ महाविद्यालयस्य संयुक्त तत्वावधाने सप्तदश दिवसीया कार्यशाला जुलाई 30 दिनांकतः अगस्त 5 दिनांकं यावत् आयोजिता यत्र पंडित राज जगन्नाथस्य काव्यशास्त्रीयम् अवदानम् अधिकृत्य विद्वांसः निजविचारान् उपस्थापितवन्तः।
एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे। अयि रसिकाः श्रोतारः, अद्य बाल मनोवल्लरी प्रभागे मम सहयोगिनी साधना शर्मा प्रस्तोति बालकाव्यमेकम्। बालाः, अद्य अहम् एकं बालगीतं श्रावयामि। बालगीतस्य शीर्षकः अस्ति दिनचर्या। प्रातः काले स्मरणीयम् दन्तधावनं करणीयम्, सम्यक् स्नानं करणीयम्, दीवस्मरणं करणीयम्, विद्याभवनं गमनीयम्, तत्र पठनं करणीयम्, सायं नाट्यं नटनीयम्, रात्रौ शयनं शयनीयम्। मान्यः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतमिति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्य द्योतकं संस्कृत हिन्दी बांग्ला भाषा संगमम्। प्रथमं वाक्यमस्ति, त्रिवर्ण ध्वजः भारतस्य राष्ट्रिय ध्वजः अस्ति। पहला वाक्य है, भारत का राष्ट्रिय ध्वज तिरंगा झंडा है। बंगाली में भारतेर जातियो पताका तिरंगा पताका। द्वितीयं वाक्यमस्ति, राष्ट्रिय ध्वजस्य मध्ये नीलवर्णस्य चक्रः अस्ति। दूसरा वाक्य है, राष्ट्रिय ध्वज के बीच में नीले रंग का चक्र है। बंगाली में जातीय पताकार माझखाने एकटी नील वृत्त रहेछे। तृतीयं वाक्यमस्ति, ध्वज मध्ये चक्रे चतुर्विंशति ही अराः सन्ति। तीसरा वाक्य है, ध्वज के मध्य में स्थित चक्र में 24 तीलियां हैं। बंगाली में जातीय पोताकार माझखाने अवस्थित चक्रे 24 मुखपात्र रहेछे। चतुर्थं वाक्यमस्ति, एते अराः अहोरात्रं परिश्रमस्य परिचायकाः सन्ति। चौथा वाक्य है, यह तीलियां अहर्निश परिश्रम करने का परिचायक हैं। बंगाली में एई मुखपात्र किंबा अहर्निश दिन रात्र परिश्रमेर लक्षण। पंचमं वाक्यमस्ति, देशे राष्ट्रिय उत्सवेषु त्रिवर्ण ध्वजस्य ससम्मानं उत्तोलनं भवति। पांचवा वाक्य है, पूरे देश में राष्ट्रीय उत्सवों पर तिरंगा झंडा फहराया जाता है। बंगाली में सारा देशी जातीय उत्सवे तिरंगा पोता का उत्तोलन करा हुए। धन्यवाद। संस्कृत भाषाया सह बांग्ला भाषाया अयम संयोग स्यात् नूनम आह्लादकर ज्ञानवर्धकश्च। मित्राणि, इदानीम् आन्वीक्षिकी इत्याख्ये प्रभागे इतिहासगतानां कतिपयानां घटनानां स्मरणं क्रियते। अगस्तमासस्य प्रथमे दिनांके आसीत् प्रख्यातस्य स्वातन्त्र्य वीरस्य लोकमान्य बाल गंगाधर तिलक वर्यस्य पुण्यतिथिः। अगस्तमासस्य तृतीये दिनांके आसीत् सुप्रसिद्धस्य हिन्दी कवेः मैथिली शरण गुप्त वर्यस्य जन्मदिवसः। मासेऽस्मिन् चतुर्थे दिनांके आमानिता भक्तवरस्य तुलसीदासस्य जयन्ती। सहृदया श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तन वेला सम्प्रति समापन्नास्ति। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल संकेतः अस्ति संस्कृत साप्ताहिकी saptahikee@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अंकम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मंगलम्। जयतु संस्कृतम्, जयतु भारतम्।